ॐ नमः कालभैरवाय। ॐ नमः महाकालाय। ॐ नमः रुद्रताण्डवमूर्तये। कालस्वयं सञ्जायते यत्र यत्र क्षणोऽपि न स्थिरो भवति, यत्र मृत्युर्न भयम् भयमेव मृत्युर्भवति। स एव कालभैरवः शिवस्य क्रोधमूर्तिरनन्तः। श्मशानभूमौ नृत्यति देव भस्माङ्गरागं वहन् सदा। जटाजूटे गङ्गाधारा नेत्रयोज्ज्वलति कालानलः। डमरुकनिनादै दिशो कम्पन्ते भैरवनादै लोकः विदीर्यन्ते। भूतप्रेतपिशाचगणाः नृत्यन्ति तस्य पादयोः। कालभैरवताण्डवं कुरुते नृतेन धर्मो न च धर्मा न पुण्यं न पापं तत्र केवलं सत्यं प्रलयात्मकम्। यस्य हृदये कालचक्रं भ्रमति स एव कालभैरवः। यस्य दृष्ट्या संसार दह्यते स एव महाभैरवः। अट्टहासेन त्रैलोक्यं कम्पते शब्दमात्रेण सृष्टिर्विलीयते। सप्तलोकाः पतन्ति शून्ये क्षणमात्रेण कालपाशे। नृशंसो न च करुणः साक्षी मात्रं स निर्लेपः। न बन्धनं न मोक्षः नारम्भो न अन्तः। कपालमाला वहन् देव रक्तवस्त्रं समावृता। शूलधारी खड्गपाणि कालस्यापि कालः सः। भैरवस्य पादस्पर्शे अहङ्कारो नश्यति। मूढचित्तं विदीर्यते सत्यबोधो जायते। यस्मरति भैरवनाम न स पश्यति भयम्। यः जपति भैरवमन्त्रं न स बद्धो भवति कर्मणा। ॐ ह्रीं कालभैरवाय नमः। ॐ ह्रीं महाभैरवाय नमः। ताम्रा कपालिने नमः। ताण्डवं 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 कालस्य नर्तनं घोरं लयसृष्ट्यो सङ्गमस्थले। भैरवः नृत्यति निर्भयम्। चरणाघाते पर्वता विदीर्यन्ते। नेत्रदृष्ट्या सागरा शुष्यन्ति। वाणीमात्रेण धर्मराजः मौनं व्रजति। यमः स्वयं कम्पते। न ब्रह्मा न विष्णुः न इन्द्रः न च वरुणः। कालभैरवस्यान्ते सर्वे लयं प्रयान्ति। यत्र कालोऽपि क्षणः भवति तत्र भैरवः स्थिरः। यत्र सर्वं नश्यति तत्र स एव साक्षी। श्मशानदीपप्रकाशे ताण्डवलीलां करोति सा। चण्डहासेन लोकान् पश्यन् सत्यम् उद्घोषयति। न मां रक्षति धर्मः न मां रक्षति देवता। यः भैरवं शरणं याति स एव मुक्तो भवति। ॐ नमः शिवभैरवाय। ॐ
नास्ति न ताण्डवं केवलं नृत्यमिदं चेतनाया विस्फोटनम् अहङ्कारस्य मरणम् आत्मतत्त्वस्य जागरणम् यप्पट्टिकालभैरवता नगरम् श्रद्धया शुद्धचेतसा स याति भयातीतं मार्गम् शिवत्वं प्राप्नोति निश्चितम्।